पुण्यं सर्वलोकप्रियं प्रणमामि सदाशिवं मङ्गलां सुवनां शुद्धां निष्करां परमाङ्गलां विश्वविश्वेश्वरीं विश्वमातरं चण्डिकां प्रणमामिदं पार्वतीव मयि देवीं सर्वलोकभयावहां ब्रह्मेश विष्णुमितां प्रणमामि सदाशिवां विन्धस्तां विन्धनिलयां दिव्यस्थानां निवासिनीं योगिनीं योगमायां च सृष्टिकां प्रणमाम्यहम् ईशार मातरं देवीं ईश्वरं ईश्वरप्रियां प्रणतोऽस्मि सदा दुर्गां संसारार्थकार्यम् ृष्टि नमस्तु शरीरं नवाधुनान् एकमेव हि जानामि
चरणाब्जं तां भक्तिं हृदि संभाव्य सावगतां प्रतिज्ञच वच्छ देवी विदस्थानं मह्यं दत्ता वरान् अहं पुण्यदत्तं भक्तिभावेन पत्रं पुष्पं फलं जलम् রোদ করা